सोम, पश्य एतत् चित्रम्। अतीव सुन्दरम्। एतत्तु अजन्तागुहानां चित्रं प्रतीयते। आम्, महाराष्ट्रप्रदेशे स्थिताः एताः अजन्तागुहाः एव। अहो, दृष्टम्, अत्र तु अनेकानि जातकचित्राणि अट्टङ्कितानि सन्ति। जातकं किं भवति? अहं न जाने। आचार्यं प्रक्ष्यामः। गुरुवर, जातकं किं भवति? जातकम् अर्थात् जन्म। जातकमाला इति नाम्नि पुस्तके भगवतः बुद्धस्य पूर्वजन्मनः विविधाः कथाः सन्ति। एतासु परहिताय सर्वस्वं त्यक्तव्यम् इत्येव शिक्षितम्। एतादृशीम् एकां कथां कथयामि। एवं वयम् एतादृशीं कथां श्रोतुम् उत्सुकाः। श्रूयतां तावत्। बौद्धाचार्यस्य आर्यशूर्यस्य जातकमालायाः शिविजातक आधारिता एषा कथा।